व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिः प्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्य व्याख्याने। मान्याः साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य प्रथमपादस्य विचारः प्रचलति। अद्य धातोस्तन्निमित्तस्यैव क्रय्यस्तदर्थे भव्यप्रवये च छन्दसि इति सूत्राणां व्याख्यानं भवति। तत्रादौ धातोस्तन्निमित्तस्यैव इति सूत्रस्य व्याख्यानं विधीयते। पूर्वं काशिका ग्रन्थानुसारेण, अनन्तरं महाभाष्यानुसारेण। धातोस्तन्निमित्तस्यैव इति सूत्रे एचो यवायावः इति सूत्रात् एचः इत्यस्य अनुवृत्तिः भवति। अथ च वान्तो इ प्रत्यये इति सर्वमपि सूत्रम् अनुवर्तते। अर्थः एतस्य काशिकाकारेण विहितः। धातो यः एच तन्निमित्तः यः यकारादि प्रत्ययः प्रत्यय निमित्तः तस्य यकारादौ प्रत्यये परतः वान्तादेशः भवति। प्रयोगाः अत्र दत्ताः सन्ति। लभ्यं, पव्यं, अवश्यलाभ्यं, अवश्यपाप्यम्। अत्र लूय छेदने पूय पवने धातोः अत्र यत् प्रत्ययः अत्र आर्धधातुकसंज्ञकत्वात् यत् प्रत्ययस्य अत्र सार्वधातुकार्धधातुकयोः इत्यनेन गुणे लो यम पोयम इत्यवस्थायाम् अत्र अनेन सूत्रेण अवादेशः भवति। तो अत्र एतत् सूत्रं संघटते न वा इति पूर्वं विचार्यते। धातु संबंधी एच अत्र वर्तते। लो घटकः ओकारः, पो घटकः ओकारः। स च एच यकारादि प्रत्यय निमित्तः। कथं? य प्रत्ययस्य आर्धातुकत्वात् तादृश आर्धातुक संज्ञक यकारादि प्रत्ययाव्यवहित पूर्वत्व विशिष्टस्य लूपु इत्यत्र सार्वधातुकार्धातुकयोः इति सूत्रेण अत्र गुणः संजातः। अतः धातु संबंधी यः एच लो पो इत्यत्र ओकारः सः यकारादि प्रत्यय निमित्तः भवति। अतः तस्य ओकारस्य स्थाने अनेन सूत्रेण अत्र अवादेशस्य विधानं भवति। तेन वर्णसम्मेलने सति लभ्यं पव्यम् इति जायते। एवमेव अवश्यलाभ्यम् अवश्यपाव्यम् इत्यत्र ण्यत् प्रत्ययः तत्र वृद्धौ सत्यां लौ इति पौ इति भवति। अत्र अच्योण् इति सूत्रेण वृद्धिः भवति। अयमपि तत्र लो घटकः औकारः, पौ घटकः औकारः तत्र यकारादि प्रत्यय निमित्तकः भवति। तस्मात् हेतोः तस्यापि स्थाने अनेन सूत्रेण आवादेशे सति अवश्यलाभ्यम् अवश्यपाव्यम् इत्यनयोः प्रयोगयोः सिद्धिर्जायते। अत्र विचारः वर्तते। धातोः इति किम्?
अत्र धातोस्तन्निमित्तस्यैव अत्र धातुः ग्रहणस्य का आवश्यकता केवलम् एतदेव सूत्रं स्यात् तन्निमित्तस्यैव किन्तु तन्निमित्तस्य भी इत्युक्ते प्रादिपदिकमपि एतादृशं वर्तते यत्र तद्घटकः ओकारः तावत् यकारादि प्रत्यय निमित्तकः भवति तत्रापि स्यात् प्रश्नः भवति प्रातिपदिकस्य नियमो मा भूत् एतदर्थम् अत्र धातोः ग्रहणं कृतं वर्तते अर्थात् धातोरेचश्चेत् वान्तादेशः तर्हि तन्निमित्तस्य इत्येव नियमः स्यात् यकारादि प्रत्यय निमित्तकस्य एचश्चेद् वान्तादेशः तर्हि धातोरेव तत्र इति नियमः न स्यात् अन्यथा किं भवेत् प्रातिपदिकस्य नियमः मा भूत् तत्र को दोषः बाभ्रव्यः इत्यत्र एव स्यात् इह न स्यात् गव्यं नाप्यम् इत्यत्र अतः तद्वारणाय अत्र धातोः इति ग्रहणं क्रियते यदा धातोः इति ग्रहणं क्रियते तर्हि धातोरेचश्चेद् वान्तादेशः तर्हि यतकारादि प्रत्ययनिमित्तस्यैव इत्येव नियमः भवति यकारादि प्रत्यय निमित्तकस्य वान्तादेशस्तेर्हि तर्हि धातोरेव इति नियमः न भवति अन्यथा गव्यं नाव्यम् इत्यस्य सिद्धिः न स्यात् अग्रे तावत् तन्निमित्तस्य इति विषये विचारः भवति अत्र तन्निमित्तस्येति किम् इति कथं तन्निमित्तस्य इति ग्रहणं कृतं वर्तते तदा उच्यते अन्यत्रापि यकारादि प्रत्ययाः भवन्ति किन्तु तत्र ओकारः तन्निमित्तकः न भवति तत्रापि एते आदेशाः न भवन्तु अयादयः तदर्थम् अत्र तन्निमित्तस्य ग्रहणं कृतं वर्तते तेन उपोयते अत्र यः ओकारः सः यकारादि प्रत्ययः निमित्तकः नास्ति अतः अत्र अवादेशः न भवति अन्यथा तन्निमित्तग्रहणम् अत्र न कृतं स्यात् तर्हि अन्निमित्तस्य अत्र उपोयते इत्यत्र ओकारस्यापि अवादेशस्य प्रसक्तिः भवेत् इति कृत्वा तन्निमित्तस्य ग्रहणं कृतं वर्तते एवमेव अव्यत लौयमानिः पौयमानिः अत्रापि अत्र लौयमानिः पौयमानिः इत्यत्र लूयमान पूयमान इत्यस्मात् अत्र अतई सूत्रेण अत्र इय प्रत्ययः सञ्जातः एवमेव अत्र अपरोपि विचारः भवति भवतु नाम धातोस्तन्निमित्तस्य इत्येतत् सूत्रं किन्तु एवकार करणस्य का आवश्यकता है धातोस्तन्निमित्तस्यैव इति यत् कथितं वर्तते तत्र एवकारस्य का आवश्यकता वर्तते प्रश्नः अयं वर्तते एवकार करणं किमर्थम् अत्र काशिकाकारः वदति धात्ववधारणं यथा स्यात् धातोरेचश्चेद्वान्तादेशः अत्र तन्निमित्तावधारणं मा भूत् धातोरवधारणं स्यात् धातोरेचश्चेद्वान्तादेशः तर्हि तन्निमित्तस्य एवं रूपेण स्यात् अर्थात् यकारादि प्रत्यय निमित्तकस्य धातु संविधिना एचः एव अवादेशः भवति इति तात्पर्यं जायते तेन अत्र किं स्यात् अत्र धातोरेचः एव वान्तादेशः तर्हि तन्निमित्तस्य इति नियमः भवति एवकारस्य तत्र संवादः अन्यथा किं भवेत् तत्र तत्र तन्निमित्तस्य हि धातोश्च अधातोश्च भवति अर्थात् यकारादि प्रत्यय निमित्तकस्य एचः स्थितिः धातोरपि वर्तते प्रातिपदिकस्यापि वर्तते यथा अत्र बाभ्रव्यः अवश्यलाभ्यं लभ्यं तो अवश्यलाभ्यं लभ्य इत्यत्र धातुः वर्तते बाभ्रव्यः इत्यत्र तावत् तो प्रातिपदिकस्य वर्तते अतः अत्र केवलं धातु विषये प्रवृत्तिः भवेत् अन्यत्र न भवेत् अन्यत्र तादृशः यकारादि प्रत्यय निमित्तता इत्यादि रूपेण तादृशः सम्बन्धः न स्यात् एतदर्थम् अत्र एवकारः वर्तते अत्र
एतस्य एव करणस्य विषये अत्र पदमञ्जरीकारः कथयति इष्टतः अवधारणार्थः इत्युत्तरम्। इष्टतः अवधारणार्थः एवकारः वर्तते इत्येव रूपेण तत्र पदमञ्जरीकारः अपि एतस्य विषये वदति। अत्र विषये यद्यपि न्यासेपि भूयान् विचारः वर्तते, किन्तु अस्माकं मुख्यविचारस्य विषयः तावत् भाष्यग्रन्थः वर्तते इति कृत्वा तत्र अधिकं नोच्यते। वस्तुतः भाष्येपि एवकार विषये एव विचारः समागतः। एवकारः किमर्थः इति प्रश्नः एव तत्रैव आगतः। तत्र समाधानं भवति नियमार्थः। नियमार्थः अत्र वर्तते। तत्र पुनः भाष्यकारः कथयति नैतदस्ति प्रयोजनम्, अर्थात् नियमार्थः इति प्रयोजनः एवकारस्य वर्तते इति भवान् वदति, तादृशं प्रयोजनम् एतस्य नास्ति। कथमिति? यतोहि एवकारं विनापि नियमः भवति। कथम् एवकारं विनापि नियमः भवितुमर्हति? अत्र किं प्रमाणं वर्तते? तदा उच्यते सिद्धे विधिः आरभ्यमाणः अंतरेण एवकारं नियमार्थो भविष्यति। तो सिद्धे आरभ्यमाणः विधिः, यदा किमपि कार्यं केनापि नियमेन सिद्धं वर्तते, शास्त्रेण सिद्धं वर्तते, तर्हि तथापि एवकारस्य यः आरम्भः वर्तते तद् विनापि तत्र नियमार्थः भवति। सिद्धे स्थिति आरभ्यमाणः विधि नियमार्थाय कल्पते या नियमाय कल्पते एवं रूपेण तत्र वाक्यं वर्तते। तो सिद्धे विधि आरभ्यमाणः अंतरेण एवकारम्, अर्थात् एवकारं विनापि नियमार्थः भविष्यति। यदा एवकारं विनापि नियमार्थः भविष्यति तर्हि अत्र एवकारस्य अधिकस्य उच्चारणस्य का आवश्यकता इति प्रश्नस्य मुख्यः आशयः भवति। अत्र भाष्यकारः कथयति इष्टतः अवधारणार्थः, अर्थात् इष्टस्य अवधारणस्य सिद्धिर्भवेत् एतदर्थम् अत्र एवकारः कृतः वर्तते। इष्टतः अवधारणार्थस्तर्हि यथैवं विज्ञायेत धातोस्तन्निमित्तस्यैवेति, अर्थात् धातोरेचश्चेद्वान्तादेशः तर्हि तन्निमित्तस्य इत्येव नियमः स्यात्। नैवं विज्ञायि धातोरेचः धातोरेव तन्निमित्तस्य, अर्थात् यकारादि प्रत्यय निमित्तस्य धातोरेव एचः अवादयः भवन्ति इति नियमः न स्यात्। चेत् अयं नियमः स्यात् तर्हि का हानि भवतु नाम अयमपि नियमः। तदा उच्यते अधातोः तन्निमित्तस्य न स्यात्। एवं भूतः यः एच् यश्च यकारादि प्रत्यय निमित्तकः वर्तते, किन्तु सः धातु संबंधी नास्ति अपितु प्रातिपदिक संबंधी वर्तते, तत्र अयादयः न स्युः। यथा अत्र शङ्कव्यं दारु पिचव्यः कर्पासः इति अत्र एतो प्रयोगो अत्र उदाहृतौ वर्तेते। अत्र शंकु शब्दः, पिच शब्दः। तो अत्र शंकु शब्दात् अत्र यत् प्रत्ययः अत्र यकारादि प्रत्यय परे अत्र और गुणः इत्यनेन गुणः भवति, एवमेव पिचव्यः इत्यत्रापि। अत्र यकारादि प्रत्यय निमित्तः ओकारः, शंको घटकः ओकारः, पिचो घटकः ओकारः, तत्र अवादेशः न स्यात्। कथमिति? यकारादि प्रत्यय निमित्तस्य एचश्चेत् वान्तः देशः तर्हि धातोरेव इति नियमः यदा क्रियते तर्हि अयम् एचः यः एच् वर्तते, ओकारः शंको इत्यत्र पिचो इत्यत्र सः यकारादि प्रत्यय निमित्तस्तु वर्तते, किन्तु धातु संबंधी न वै वर्तते। अतः तस्य अयादयः न स्युः इति कृत्वा अत्र एवकारः विज्ञायते, एवकारः गृह्यते सूत्रे धातोस्थ निमित्तस्य इत्यत्र। तेन नियमः भवतु धातोरेचश्चेद्वान्तादेशः
तर्हि तन्निमित्तस्य इत्येव नियमः जायते, भिन्नः नियमः न प्रवर्तते। फलतः शङ्कव्यम् इत्यत्र पिचव्यः इत्यत्रापि अत्र अवादेशः भवति त्वान्तो इ प्रत्यये इति सूत्रेण, तदा कश्चित् दोषः न जायते। एवं विचारः अत्र सञ्जातः। एतस्मिन् सूत्रे कैयट ग्रन्थः नास्ति, अतः कैयट विषये किमपि निवेदनं न कर्तुं शक्यते। अग्रे सूत्रं वर्तते क्रय्यस्तदर्थे। क्रय्यस्तदर्थे इत्यतः प्राक् क्षय्यजय्यौ शक्यार्थे इति सूत्रं वर्तते, किन्तु एतस्मिन् सूत्रे भाष्यग्रन्थः नास्ति, अतः तद्विषये नोच्यते। क्रय्यस्तदर्थे इति सूत्रविषये काशिकाकारः कथयति, क्रीणातेर्धातोः तदर्थे क्रयार्थं यत्तत् तस्मिन् अभिधेये यति प्रत्यये परतः अयादेशो निपात्यते। क्रय्यो गौः क्रय्यः कम्बलः क्रयार्थं यः प्रसारितः स उच्यते। तदर्थ इति किं क्रेयं नो धान्यं न चास्ति क्रय्यम्। अर्थात् अत्र ग्रन्थकारः वदति, तत्र क्री द्रव्य विनिमये इति धातुः वर्तते। तदर्थे, तदर्थे नाम प्रकृत्यर्थे, क्रयार्थं यत्, तदर्थे क्रयार्थं यत् तस्मिन् अभिधेये यति प्रत्यये परतः अयादेशस्य निपातनं भवति। यथात्र क्रय्यः गौः, अत्र एतद्विषये यद्यपि अत्र क्रय्यः गौः अर्थात क्रयणार्थम आपणे प्रसारिता या गौः सः गौः क्रय्यः भवति इति विषये तादृशम् उक्तं वर्तते। क्रेतारः इमां गां क्रीणीयुः इति तत्र ध्येयः भवति तस्य जनस्य विक्रेतुः। अत्र तदर्थम् अत्र क्री धातोः, अत्र क्री द्रव्य विनिमये इति धातोः अत्र यत् प्रत्ययः, यत् प्रत्यये सति अत्र गुणः भवति सार्वधातुकारधातुक इति सूत्रेण क्रेय इति जायते। अत्र अनेन सूत्रेण निपातना तत्र अय प्रत्ययः भवति, अय आगमः, अय आदेशः भवति, क्षमतां, तेन क्रय या इत्यवस्थायां वर्णसम्मेलने अत्र क्रय्यः गौः इति भवति। एवं क्रय्यः कम्बलः, एतस्य विषये अत्र काशिकाकारः कथयति, क्रयार्थं यः प्रसारितः स उच्यते। क्रयार्थं यः प्रसारितः एतस्य तात्पर्यं यथा सिद्धान्तकौमुद्याम् उक्तं वर्तते, यत् क्रेतारः क्रीणीयुः इति बुद्ध्या आपणे प्रसारितं यद् वस्तु तद्वस्तु क्रय्यं वर्तते, तेन गौः अत्र कृतः वर्तते, कम्बलः अपि तथा वर्तते इति कृत्वा तत्र एतौ प्रयोगौ क्रय्यौ गौः क्रय्यः कम्बलः इति प्रयोगौ द्वौ अत्र दत्तौ वर्तेते। तत्र प्रश्नः भवति, तदर्थ इति किम्? क्रेतारः क्रीणीयुः इति बुद्ध्या यद् वस्तु आपणे प्रसारितं तदर्थं किं वर्तते इति, तदर्थ इति किम् इति किमर्थम् अत्र तदर्थ शब्दः दत्तः वर्तते। तदा उच्यते, क्रेयं नो धान्यं न चास्ति क्रय्यम्। अर्थात नो धान्यं क्रेयं, क्रेतुं योग्यं वर्तते, किन्तु क्रय्यं नास्ति। कश्चन अत्र आगत्य नो धान्यम् अत्र क्रीणीत तदर्थं न प्रसारितं वर्तते, अस्माकं कृते वर्तते इति कथनस्य आशयः वर्तते। अतः क्रेतारः क्रीणीयुः इति बुद्ध्या अत्र धान्यम् आपणे नैव प्रसारितम् इति कृत्वा अत्र क्रेयं नो धान्यम् इत्येव प्रयोगः भवति। अर्थात् अत्र निपातनात् अयादेशः न विजायते। अतएव तत्र उदाहरणे एव दत्तं, न चास्ति क्रय्यम्, एतद्वस्तु क्रय्यं नास्ति इत्यर्थः।
इति काशिकाकारः एतत् सूत्रम् अत्र व्याख्यातवान्। न चेहास्ति क्रय्यम् इति विषये अत्र पदमञ्जरीकारः कथयति आपणे विक्रयाय प्रसारितं धान्यं नास्ति इत्यर्थः। केचित्तु क्रय्य शब्दे क्रीणाति विक्रिये वर्तते इत्याह, अर्थात क्री धातुः विक्रीणाति इत्यर्थे वर्तते इति कृत्वा क्रय्यम् इत्यनेन विक्रयणार्थे प्रसारितं वस्तु इति अर्थं कुर्वन्ति। तेन आपणे विक्रियाय प्रसारितं द्रव्यं क्रय्यम् इत्युच्यते। एवं रूपेण एतस्य व्याख्यानम् अत्र हरदत्तः करोति। अस्तु तावत् भाष्यग्रन्थं पश्यामः वयं। भाष्ये कीदृशः विचारः अत्र दत्तः वर्तते। अत्र तदर्थे इति शब्दविषये भाष्यकारस्य विचारः आदावेव प्रवर्तते। तत्र ततः इत्यनेन किं प्रतिनिर्दिश्यते, यतोहि तत् इति शब्दः सर्वनाम भवति। सर्वनाम शब्दः यः भवति सः तावत् प्रकरणस्यापि बोधकः भवति, बुद्धिस्थस्यापि बोधकः भवति इति कृत्वा तत् इति पदेन कस्य निर्देशः अत्र तत्र भवता उच्यते इति धिया अत्र तत् इत्यनेन किं प्रतिनिर्दिश्यते इति भाष्यकारः वदति। तदा उच्यते स एव अर्थः इति तदर्थः। स एव अर्थः इत्यस्य किं तात्पर्यम्? अर्थात क्री धातुः प्रकृतिः, तो तस्याः प्रकृतेः यः अर्थः स एव तदर्थः वर्तते। अतएव अत्र भवति स एव क्रीणात्यर्थः इति भाष्यकारस्य पङ्क्तिः वर्तते। तेन किं भवति? इहमाभूत् क्रेयं नो धान्यं न चास्ति क्रय्यम् इति पंक्तिरेव एषा भाष्यकारस्य। सा एव पंक्तिः तत्र काशिकाकारेणापि अत्र स्वीकृता वर्तते। एतद्विषये कैयटः किञ्चित् विचारयति। कैयटः कथयति प्रकृत्यर्थस्य अप्राधान्यात् परामर्शः न युक्तः। तो प्रकृत्यर्थ प्रत्ययार्थयोः प्रत्यार्थस्यैव प्राधान्यम् इति नियमः कश्चन वर्तते। तेन प्रकृत्यर्थस्य अप्राधान्यं भवति। यः सर्वनाम सप्रधानस्य परामर्शी भवति। अतः अत्र तदर्थ इत्यत्र तत् इति पदेन प्रत्ययार्थस्य परामर्शः स्यात् न तु प्रकृत्यर्थस्य इति धिया अत्र उच्यते प्रकृत्यर्थस्य अप्राधान्यात् परामर्शः न युक्तः, प्रत्ययार्थ परामर्शेऽपि तदर्थग्रहणम् अयुक्तं। तथा हि यदि स एव अर्थः तदर्थः इति उच्यते इति तत्पुरुषः आश्रियते तदा अवश्यमेव स्वस्मिन्नर्थे अर्थात् क्रयणार्थे क्रय शब्दः वर्तते इति नार्थः तदर्थग्रहणेन। अर्थात् अत्र यदा स एव अर्थः तदर्थः इति तत्पुरुषः श्रियते तदा अवश्यमेव स्वस्मिन् अर्थे क्रय शब्दः वर्तते। तो स्वयमेव स्वस्मिन् अर्थे स स्यात्। प्रकृतिः स्वम् अर्थमेव कथयति। तो तर्हि पुनः तद् विषये तदर्थ इति कथनस्य का आवश्यकता वर्तते? क्रय इति शब्दः तस्मिन् अर्थे तु स्यादेव प्रकृत्यैव। तर्हि अत्र तदर्थग्रहणस्य आवश्यकता नास्ति। अथ सः अर्थः यस्य असौ तदर्थः शब्दः तदा शब्दस्य वृत्य संभवात् तदर्थ ग्रहणम् अनर्थम् इति मत्वा पृच्छति। अर्थात् तत् इत्यनेन किं प्रतिनिर्दिश्यते? प्रश्नस्य आशयः कः? यदि प्रकृत्यर्थः गृह्यते तदा तेनैव प्रकृत्यैव प्रकृत्यर्थस्य ज्ञानस्य सत्त्वात् तदर्थं तदर्थ इति शब्दस्य आवश्यकता नास्ति। यदा सः अर्थः यस्य सः तदर्थः शब्दः इत्युच्यते तदा शब्दे शब्दस्य वृत्य संभवात्, अर्थात शब्दस्य वृत्तिः अर्थे भवति नति शब्दे। तर्हि शब्दे शब्दस्य वृत्य संभवात् तदर्थ ग्रहणम् अत्र अनर्थकम् इति मत्वा भाष्यकारस्य अयं प्रश्नः यत्तत् इत्यनेन किं प्रतिनिर्दिश्यते। अग्रे तावत्
काशिकाकारः भाष्यकारस्य यत् कथनं स एव क्रीणात्यर्थः तेन एतस्य आशयं प्रकटयति कैयटः प्रधानस्य परामर्शासंभवे गुणभूतस्य प्रकृत्यर्थस्य विनिमय लक्षणस्य परामर्शः तस्मै क्रयाय यत् आपणे गवादि द्रव्यं व्यवस्थापितं तत्र क्रय शब्दो निपात्यते इति सामान्येन तात्पर्यम् अत्र कैयटः भाष्यकारस्य उपस्थापयति। अत्र क्रेयम् इति यत् कथनं वर्तते भाष्ये क्रेयं नो धान्यं न चास्ति क्रय्यम् इति विषये अत्र कैयटः कथयति मूल्येन उपादातव्यम् इत्यर्थः। मूल्येन उपादातव्यम् इति क्रय्यं न चास्ति क्रय्यम् आपणे क्रयाय प्रसारितं धान्यं नास्ति इत्यर्थः। अग्रे तावत् कैयटः कथयति केचित्तु क्रय शब्दे क्रीणातिः विक्रये वर्तते इति व्याचक्षते। एतादृशमेव व्याख्यानं कैयटानुसारी एव हरदत्तेनापि कृतं वर्तते। तो क्रय शब्दे क्रीणाति अत्र क्रय शब्दे क्रीणाति वर्तते अर्थात क्रय शब्दे अर्थे अत्र क्रीणाति अत्र क्री धातु एव वर्तते। तो क्रीणातु अत्र विक्रये वर्तते अतः तादृशः तस्य अर्थः भवति तेन आपणे विक्रयार्थं द्रव्यं यन्यस्तं तत् क्रय्यं भवति इत्येवं रूपेण अत्र एतस्य विषये अत्र दत्तं वर्तते। अत्र केचित्तु इति विषये नागेशः अपि किञ्चित् वक्ति। सः कथयति विक्रयो नाम लाभेच्छया द्रव्यग्रहण पूर्वं धान्यादि दानम्। अत्र बोधे एव विशेषः न तु फले इत्येवं रूपेण व्याख्यानं वर्तते नागेशस्यापि। तात्पर्यम् इदमेव वर्तते अत्र तदर्थ इत्यनेन तत्र क्री धातुः यः वर्तते तस्य प्रकृत्यर्थत्वेन तस्य ग्रहणं वर्तते। तेन यत् विक्रयणार्थं यद् वस्तु प्रसारितं वर्तते तस्यैव अत्र क्रय शब्देन ग्रहणं भवति। तस्मै क्रयाय यदापणे गवादि द्रव्यं व्यवस्थापितं तत्र के शब्दो निपात्यते इत्येवं रूपेण यत् कैयटस्य व्याख्यानं तद् उचितं वर्तते। अस्तु तावत् अग्रे सूत्रं वर्तते भय्य प्रवय्ये छन्दसि। एतत् सूत्रम् अपि भय्य प्रवय्य भय्यं प्रवय्यम् एतस्य निपातनं विदधाति। अत्र काशिकाकारः वदति विभेते धातोः प्रपूर्वस्य च वो वि इत्येतस्य यति प्रत्यये परतः छन्दसि विषये अयादेशो निपात्यते। भय्यं किलासीत् वत्सतरी प्रवय्या। अत्र एवं अत्र वर्तते। अत्र भी भये धातोः अत्र किं भवति तो कृत्यल्युटो बहुलम् इत्यनेन अत्र अपादाने अर्थे यत् प्रत्ययः बिभेति यस्मात् तद् भय्यम् इति तात्पर्यं वर्तते। अत्र भी धातोः प्रत्यलुटो बहुलम् इति सूत्रेण अपादाने यत् प्रत्ययः अनन्तरम् अत्र गुणे निपातनात् अयादेशे भय्यम् इति तत्र सिद्ध्यति। भय्यं किलासीत् विभेत्यस्मात् इति भय्यम्। एवं प्रवय्या इत्यत्र इति स्त्रियामेव निपातनं भवति। तो प्रवेति या सा प्रवय्या अत्रापि यत् प्रत्ययस्य निपातनं भवति। अथ च अनेन अत्र अयादेशस्य निपातनं भवति इति रीत्या अत्र प्रवय्या स्त्रियामेव निपातनं भवति। अन्यत्र प्रवेयम् इत्येव भवति। छन्दसि इति किम्? छन्दसि इति कथं वर्तते?
अर्थात लोके भेयं प्रवेयम् इत्येव सिद्ध्यति। लोके तावत् अत्र अयादेशस्य निपातनं न भवति इत्यर्थः। अग्रे वार्तिकं वर्तते हृदय्या आप उपसंख्यानम्। अत्र हृदय्या आपः एकं सूत्रं वर्तते भवेत् छन्दसि। तत्र हृदि भवः, अत्र आप इत्युच्यते यदा विशेषत्वेन तर्हि हृदि भवाः इति विग्रहः भवेत्। तत्र भवेत् छन्दसि सूत्रेण अत्र यत् प्रत्ययः, तत्र हृद या इति भवति। अत्र हृद घटकः यः, अत्र किं भवति, अत्र हृदा इत्यत्र हृदा आयादेशः भवति। हृदा अत्र हृदा इति शब्दः वर्तते। हृदे भावः, हृद इत्यत्र आकारस्य आयादेशः भवति, तेन हृदय्या इति जायते। एवं अत्र उच्यते। इत्थम् एतत् सूत्रस्य व्याख्यानम् अत्र काशिकाग्रन्थे वर्तते। पश्यामस्तावत् वयं भाष्यग्रन्थं भाव्य प्रवये च छन्दसि इति सूत्रं व्याचक्षाणः भाष्यकारः कथयति। भय्यादि प्रकरणे हृदय्या उपसंख्यानम् इत्येव वक्तिपूर्वम्। किं कथयति, तत्र भय्यादि प्रकरणे हृदय्या उपसंख्यानम्, भय्यादि प्रकरणे हृदय्या उपसंख्यानम् कर्तव्यं हृदय्या आपः। हृदये भावाः इति विग्रहे भवेत् छन्दसि इत्यत्र यत् प्रत्ययः, अत्र हृद इति शब्दः अकारान्तः। तत्र हृद घटकस्य दकार घटकस्य अकारस्य अत्र अय आदेशः भवति। यत् प्रत्यये परे तेन हृदय्या भवति। यद्यपि अत्र एच नास्ति, यस्य स्थाने अयम् अय आदेशः स्यात्, किन्तु हृदय्या इति प्रयोगः वेदे भवति इति कृत्वा अत्र हृदय्या इति विषयः अत्र उत्थापितः वर्तते। तत्र अकारस्य अयादेशः कृतः वर्तते निपातनात्। अग्रे तावत् अपरमपि वार्तिकं वर्तते। तदवसि अवशरस्य च अवादेशो भवति इति वक्तव्यम्। अर्थात शर शब्दस्यापि यत् प्रत्यये परे अवादेशः भवति। अत्र प्रश्नः जायते, शरस्य अवादेशः कथं भवति? शरस्य च हृदयस्य च, अतः अब वक्तव्य, अर्थात हृद शब्दस्यापि अथ च शर शब्दस्यापि यत् प्रत्यये परे अवादेशः भवति। हृद शब्दस्य शर शब्दस्य अवादेशः इत्युक्ते अलुन्त्यस्य इति सहकारेण अत्र हृद घटकस्य दकारस्य अकारस्य एवं शर घटकस्य रकारस्य अकारस्य अत्र अवादेशः भवति। तेन हृदव्या आपः शरव्या वै तेजनम् इति रूपस्य सिद्धिर्भवति। शरव्यस्य पशूनभिघातकः स्यात्, शरव्यस्य पशूनभिघातकः स्यात् इति अत्र दत्तम्। अत्र शर शब्दस्य यति परतः कारस्य अवादेशः अत्र कृतः वर्तते। अत्र प्रश्नः भवति यत् अवशरस्य च चकारात् इत्यनेन हृद शब्दस्यापि ग्रहणं क्रियते। अत्र एतस्य वार्तिकस्य आवश्यकता वर्तते न वा? अर्थात एतद् वार्तिकं करणीयम् अथवा एतत् वार्तिकं विनापि हृदव्या आपः शरव्या वै तेजनम् अनयोः प्रयोगः सिद्धि भवितुमर्हति। एतद् विषये तत्र वार्तिककारः कथयति, भाष्यकारोऽपि तथैव कथयति, अयम् एकः पक्षः भवितुमर्हति, किन्तु अपरोऽपि पक्षः वर्तते।
कश्च अपरः पक्षः उच्यते शरुवृत्तादवा सिद्धम्। शरुवृत्तादवा सिद्धमेतत्। कथमिति अत्र श्री धातोः श्री स्त्री स्निः इत्यादि औणादिकः उप्रत्ययः तेन गुणे सति शरु इति रूपं निष्पद्यते। तस्माद् यति प्रत्यय कृते सति और गुणः इति गुणे वान्तो इ प्रत्ययः इत्यनेन यत् प्रत्यय सति शरभ्यः इत्यस्य स्वतः सिद्धिः स्यात्। तदर्थम् अत्र शरु शब्दस्य ग्रहणं न करणीयम्, यतोहि तद् विनापि तस्य सिद्धिः भवितुम् अर्हति। किन्तु हृदव्या इत्यस्य सिद्धये तत् करणीयमेव, यतोहि तद् विषये अत्र न किञ्चित् उक्तम् इति एकः पक्षः। अथवा तत्र द्वितीयः पक्षः। तृतीयः पक्षः अपि वर्तते। रिञ्जति शरुरित्यपि दृश्यते। रिञ्जति शरुरित्यपि शरु शब्दस्य प्रवृत्तिर्दृश्यते। रिञ्जति इति विषये शरु शब्दस्य प्रयोगः विद्यते। तदा शरु इति शब्दः पृथक्तया वर्तते। तस्माद् यदा यत् प्रत्ययः क्रियते तदा और गुणः इति गुणे वान्तो इ प्रत्यय इत्यनेन अवादेशे अवादेशे तत्र शरभ्यः इति वक्तुं शक्यते। अपरोपि एकः पक्षः अत्र दत्तः वर्तते। शरुहस्त इति च लोके। शरुहस्त इति लोके दृश्यते। शरहस्तम् उपाचरन्ति। शरुहस्तम् उपाचरन्ति। तेन शरुहस्त इत्यस्य प्रयोगसत्वात् अत्र शरु शब्दः पृथक् वर्तते। तस्मात् यत् प्रत्यये सति शरभ्य इति प्रयोगः भवितुम् अर्हति। अतः शरभ्य शब्दस्य पृथक्तया प्रयोगं शर इत्यनेन दत्वा तत्र निपातनात् अवादेशे कृते सति शर घटकस्य आकारस्य शरभ्यः इति प्रयोगः यः साधितः तद् विषये एते अपरेपि पक्षाः अत्र स्वतन्त्रतया दत्ताः वर्तन्ते। तो इत्थम् अत्र भव्य प्रवेश छन्दसि इति विषये अत्र तादृशः विचारः अत्र भाष्ये समाहितः अत्र आगतः वर्तते। सर्वेभ्यो नमः इत्येव उक्त्वा विरमामि। नमामि च।